श्री अनन्तः नारायणः मङ्गलं भगवन् विष्णु मङ्गलं गरुडध्वजा मङ्गलं पुण्डरीकाक्षु मङ्गलायै तनुहरि ॐ श्री अनन्तः नारायणः मङ्गलं भगवन् विष्णु मङ्गलं गरुडध्वजा मङ्गलं पुण्डरीकाक्षु मङ्गलायै तनुहरि ॐ श्री अनन्तः नारायणः मङ्गलं भगवन् विष्णु मङ्गलं गरुडध्वजा मङ्गलं पुण्डरीकाक्षु मङ्गलायै तनुहरि ॐ गरुडध्वजा मङ्गलं पुण्डरीकाक्षु मङ्गलायै तनुहरि ॐ श्री अनन्तः नारायणः मङ्गलं भगवन् विष्णु